श्रीमद् नारायणीयं ध्यानश्लोकम्। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अधिसुन्दरमन्तहासं बाधालये च मनिषं हृदि भावयामि. பொன்னிற பட்டாடை அணிந்து கைகளில் சங்கு, சக்கரம், கதை, தாமரைகளை ஏந்தியவரும் கருணை கடலானவரும் ராதையுடன் கூடி அனைவரையும் தன் வசப்படுத்துபவரும் எப்பொழுதும் புன்முறுவலுடன் கூடிய குருவாயூரப்பனை தியானிக்கிறேன். தசகம் 1. ஸ்ரீ பகவானின் பெருமை, மக்கள் பெற்ற பெரும் பேறு. சாந்திரானந்தாவபோதாத்மகம் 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 அனுபமிதம் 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 காலதேசாவதிப்யாம் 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 சாந்திரானந்தாவபோதாத்மகம் அனுபமிதம் காலதேசாவதிப்யாம் நிர்முக்தம் நித்யமுக்தம் நிர்முக்தம் நித்யமுக்தம் நிர்முக்தம் நித்யமுக்தம் நிகம சதசஹஸ்ரேன நிர்பாஸ்யமானம் நிகம சதசஹஸ்ரேன நிர்பாஸ்யமானம் நிகம சதசஹஸ்ரேன நிர்பாஸ்யமானம் நிர்முக்தம் நித்யமுக்தம் நிகம சதசஹஸ்ரேன நிர்பாஸ்யமானம் அஸ்பஷ்டம் திருஷ்டமாத்ரே அஸ்பஷ்டம் திருஷ்டமாத்ரே அஸ்பஷ்டம் திருஷ்டமாத்ரே புனருரு புருஷார்த்தாத்மகம் பிரம்மதத்வம் புனருரு புருஷார்த்தாத்மகம் பிரம்மதத்வம் புனருரு புருஷார்த்தாத்மகம் பிரம்மதத்வம் தத்தாவத் பாதி சாக்ஷாத் தத்தாவத் பாதி சாக்ஷாத் தத்தாவத் பாதி சாக்ஷாத் குருபவனபுரே ஹந்த பாக்யம் ஜனானாம் குருபவனபுரே ஹந்த பாக்யம் ஜனானாம் குருபவனபுரே ஹந்த பாக்யம் ஜனானாம் சாந்திரானந்தாவபோதாத்மகம் அனுபமிதம் காலதேசாவதிப்யாம் நிர்முக்தம் நித்யமுக்தம் நிகம சதசஹஸ்ரேன நிர்பாஸ்யமானம் அஸ்பஷ்டம் திருஷ்டமாத்ரே புனருரு புருஷார்த்தாத்மகம் பிரம்மதத்வம் தத்தாவத் பாதி சாக்ஷாத் குருபவனபுரே ஹந்த பாக்யம் ஜனானாம். ஏவம் துர்லப்ய வஸ்தூன் யபி சுலபதயா ஏவம் துர்லப்ய வஸ்தூன் யபி சுலபதயா ஏவம் துர்லப்ய வஸ்தூன் யபி சுலபதயா ஹஸ்தலப்தே யதன்யத் ஹஸ்தலப்தே யதன்யத் ஹஸ்தலப்தே யதன்யத் தன்வா வாசாதியா வா தன்வா வாசாதியா வா தன்வா வாசாதியா வா பஜதி பதஜனஸ் பஜதி பதஜனஸ் பஜதி பதஜனஸ் க்ஷுத்ரதைவஸ்புடேயம் க்ஷுத்ரதைவஸ்புடேயம் क्षुद्रदैव स्फुटेयम्। तन्वा वाचा धिया वा भजति बदजनस्क्षुद्रतैव स्फुटेयम्। एते तावद्वयं तु एते तावद्वयं तु एते तावद्वयं तु स्थिरतरमनसा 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 विश्वपीडापहत्यै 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 निःशेषात्मानं येनं निःशेषात्मानं येनं निःशेषात्मानं येनं गुरुपवनपुराधीशं एवाश्रयामः गुरुपवनपुराधीशं एवाश्रयामः गुरुपवनपुराधीशं एवाश्रयामः। निःशेषात्मानं येनं गुरुपवनपुराधीशं एवाश्रयामः। एवं दुर्लभ्य वस्तून् यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति पदजनस्क्षुद्रतैव स्फुटेयम्। एते तावद्वयं तु स्थिरतरमनसा विश्वपीठापहत्यै निःशेषात्मानं येनं गुरुपवनपुराधीशं एवाश्रयामः। सत्त्वं यत्तत्पराभ्यां सत्त्वं यत्तत्पराभ्यां सत्त्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् अपरिकलनतो निर्मलं तेन तावत् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते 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 वपुरिति बहुशः श्रूयते व्यासवाक्यम् वपुरिति बहुशः श्रूयते व्यासवाक्यम् वपुरिति बहुशः श्रूयते व्यासवाक्यम्। भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वात् यदच्छादित तत्स्वच्छत्वात् यदच्छादित तत्स्वच्छत्वात् यदच्छादित परसुखचिद्गर्भनिर्भासरूपम् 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 तत्स्वच्छत्वात् यदच्छादित परसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते तस्मिन् धन्या रमन्ते तस्मिन् धन्या रमन्ते श्रुतिमति मधुरे सुग्रहे विग्रहे ते श्रुतिमति मधुरे सुग्रहे विग्रहे ते श्रुतिमति मधुरे सुग्रहे विग्रहे ते तस्मिन् धन्या रमन्ते श्रुतिमति मधुरे सुग्रहे विग्रहे ते। सत्त्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वात् यदच्छादित परसुखचिद्गर्भ निर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमति मधुरे सुग्रहे विग्रहे ते। निष्कम्पे नित्यपूर्णे। निष्कम्पे नित्यपूर्णे। निष्कम्पे नित्यपूर्णे। निरवधि परमानन्द पीयूषरूपे। निरवधि परमानन्द पीयूषरूपे। निरवधि परमानन्द पीयूषरूपे। निर्लीनानेकमुक्तावली। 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 सुभगतमे निर्मल ब्रह्म सिन्धौ। सुभगतमे निर्मल ब्रह्म सिन्धौ। सुभगतमे निर्मल ब्रह्म सिन्धौ। निर्लीनानेकमुक्तावली। सुभगतमे निर्मल ब्रह्म सिन्धौ। कल्लोलोल्लासतुल्यं। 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 खलु विमलतरं। खलु विमलतरं। खलु विमलतरं। सत्त्वमाहुस्तथात्मा। सत्त्वम् आहुस्तथात्मा। सत्त्वम् आहुस्तथात्मा। कस्मान्नो निष्कलस्त्वं। कस्मान्नो निष्कलस्त्वं। कस्मान्नो निष्कलस्त्वं। सकल इति वचस्त्वत्कलास्वेव भूमन्। सकल इति वचस्त्वत्कलास्वेव भूमन्। सकल इति वचस्त्वत्कलास्वेव भूमन्। कस्मान्नो निष्कलस्त्वं। सकल इति वचस्त्वत्कलास्वेव भूमन्। निष्कम्पे नित्यपूर्णे। निरवधि परमानन्द पीयूषरूपे। निर्लीनानेकमुक्तावली। सुभगतमे निर्मल ब्रह्म सिन्धौ। कल्लोलोल्लासतुल्यं। खलु विमलतरं सत्त्वमाहुस्तदात्मा। कस्मान्नो निष्कलस्त्वं। सकल इति वचस्त्वत्कलास्वेव भूमन्। निर्व्यापारोऽपि निष्कारणम्। निर्व्यापारोऽपि निष्कारणम्। निर्व्यापारोऽपि निष्कारणम्। अजभजसे। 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 यत्क्रियाम् ईक्षणाख्यां। यत्क्रियाम् ईक्षणाख्यां। यत्क्रियाम् ईक्षणाख्यां। निर्व्यापारोऽपि निष्कारणम् अजभजसे। यत्क्रियाम् ईक्षणाख्यां। तेनैवोदेति लीना। तेनैवोदेति लीना। तेनैवोदेति लीना। प्रकृतिरसति कल्पापि कल्पाधिकाले। तेनैवोदेति लीना। प्रकृतिरसति कल्पापि कल्पाधिकाले। तस्या संशुद्धम् अंशम्। तस्या संशुद्धम् अंशम्। तस्या संशुद्धम् अंशम्। कमपि तमतिरोधायकं सत्त्वरूपम्। कमपि तमतिरोधायकं सत्त्वरूपम्। कमपि तमतिरोधायकं सत्त्वरूपम्। तत्त्वं धृत्वा ददासि। सत्त्वं धृत्वा ददासि। सत्त्वं धृत्वा ददासि। स्वमहिम विभवाकुण्ठ वैकुण्ठरूपम्। स्वमहिम विभवाकुण्ठ वैकुण्ठरूपम्। स्वमहिम विभवाकुण्ठ वैकुण्ठरूपम्। सत्त्वं धृत्वा ददासि। स्वमहिम विभवाकुण्ठवैकुण्ठरूपम्। निर्व्यापारोऽपि निष्कारणम् अजपजसि यत्क्रियाम् ईक्षणाख्याम् तेनैवोधेति लीना प्रकृतिरसति कल्पापि कल्पाधिकाले। तस्याः संशुद्धमंशं कमपि तमधिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा तथासि स्वमहिम विभवाकुण्ठवैकुण्ठरूपम्। तत्ते प्रत्यग्रधाराधर तत्ते प्रत्यग्रधाराधर तत्ते प्रत्यग्रधाराधर। ललितकलायावली खेळिकारम् ललितकलायावली खेळिकारम् ललितकलायावली खेळिकारम्। लावण्यस्यैकसारम् लावण्यस्यैकसारम् लावण्यस्यैकसारम्। सुकृतिजनदृशां पूर्णपुण्यावतारम् सुकृतिजनदृशां पूर्णपुण्यावतारम् सुकृतिजनदृशां पूर्णपुण्यावतारम्। लक्ष्मी निस्सङ्गलीला लक्ष्मी निस्सङ्गलीला लक्ष्मी निस्सङ्गलीला। निलयनममृत निलयनममृत निलयनममृत। स्यन्द सन्दोहम् अन्तः स्यन्द सन्दोहम् अन्तः स्यन्द सन्दोहमन्तः। सिञ्चत् सञ्चिन्तकानां सिञ्चत् सञ्चिन्तकानां सिञ्चत् सञ्चिन्तकानां। वपुरनुकलये मारुदाघरनाथ वपुरनुकलये मारुताघरनाथ वपुरनुकलये मारुताघरनाथ। सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुदागारनाथ। तत्ते प्रत्यग्रधाराधर ललितकलायावली केलिकारम् लावण्यस्यैकसारम् सुकृतिजनदृशां पूर्णपुण्यावतारम्। लक्ष्मी निःशङ्गलीला निलयनम् अमृतस्यन्द सन्दोहम् अन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुताघरनाथ। कष्टा ते सृष्टिचेष्टा बहुधर भवखेदावहा जीववाचाम्। कष्टा ते सृष्टिचेष्टा बहुतर भवखेदावहा जीववाचाम्। इत्येवं पूर्वम् आलोचितम् इत्येवं पूर्वम् आलोचितम् इत्येवं पूर्वम् आलोचितम्। अजितमया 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 नैवमद्यापि जाने नैवमद्यापि जाने नैवम् अद्यापि जाने। इत्येवं पूर्वम् आलोचितम् अजितमया नैवम् अद्यापि जाने। नो चेज्जीवा कथं वा नो चेज्जीवा कथं वा नो चेज्जीवा कथं वा। मधुरतरमिदं मधुरतरमिदं मधुरतरमिदं। त्वत्वपुश्चित्रसार्ध्रं त्वत्वपुश्चित्रसार्ध्रं त्वत्वपुश्चित्रसार्ध्रं। नेत्रैः श्रोत्रैश्च पीत्वा नेत्रैः श्रोत्रैश्च पीत्वा नेत्रैः स्तोत्रैश्च पीत्वा परमरस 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 सुधाम्बोधिपूरे रमेरन् सुधाम्बोधिपूरे रमेरन् सुधाम्बोधिपूरे रमेरन् नेत्रैः श्रोत्रैश्च पीत्वा परमरस सुधाम्बोधिपूरे रमेरन्। कष्टा ते सृष्टिचेष्टा बहुतर भवकेतावः जीववाचाम् इत्येवं पूर्वम् आलोचितम् अजितमया नैवम् अद्यापि जाने। नो चेत् जीवा कथं वा मधुरतरम् इदं त्वत्वपुश्चित् प्रसाद्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्बोधिपूरे रमेरन्। नम्राणां सन्निधत्ते नम्राणां सन्निधत्ते नम्राणां सन्निधत्ते नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानपि सततमपि पुरस्तैरनभ्यर्थितानपि सततमपि पुरस्तैरनभ्यर्थितानपि नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानपि अर्थान् कामान् अजस्रम् अर्थान् कामान् अजस्रम् अर्थान् कामान् अजस्रम् वितरति परमानन्दसान्द्रां गतिं च वितरति परमानन्दसान्द्रां गतिं च वितरति परमानन्दसान्द्रां गतिं च अर्थान् कामान् अजस्रं वितरति परमानन्दसान्द्रां गतिं च। इत्थं निःशेषलभ्यो इत्थं निःशेषलभ्यो इत्थं निःशेषलभ्यो निरवधिकफल निरवधिकफलस् निरवधिकफलस् पारिजातो हरे त्वं पारिजातो हरे त्वं पारिजातो हरे त्वं क्षुद्रं तं चक्रवाटी द्रुमं क्षुद्रं तं चक्रवाटी द्रुमं क्षुद्रं तं चक्रवाटी द्रुमम् अभिलषति व्यर्थम् अर्थिव्रजोऽयम् अभिलषति व्यर्थम् अर्थिव्रजोऽयम् अभिलषति व्यर्थम् अर्थिव्रजोऽयम् क्षुद्रं तं चक्रवाटी द्रुमम् अभिलषति व्यर्थम् अर्थिव्रजोऽयम्। नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानपि अर्थान् कामान् अजस्रं वितरति परमानन्द सान्द्रां गतिं च। इत्थं निःशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रं तं चक्रवाटी द्रुमम् अभिलषति व्यर्थम् अर्थिव्रजोऽयम्। कारुण्यात् कामम् अन्यम् कारुण्यात् कामम् अन्यम् कारुण्यात् कामम् अन्यम् ददति खलु परे ददति खलु परे ददति खलु परे स्वात्मतस्त्वं विशेषात् स्वात्मतस्त्वं विशेषात् स्वात्मतस्त्वं विशेषात् ऐश्वर्यात् ईशतेऽन्ये ऐश्वर्यात् ईशतेऽन्ये। ऐश्वर्यातीशतेऽन्ये जगति परजने जगति परजने जगति परजने स्वात्मनोऽपीश्वरत्वम् स्वात्मनोऽपीश्वरस्त्वम् स्वात्मनोऽपीश्वरस्त्वम् ऐश्वर्यातीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति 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 प्रतिपदमधुरे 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 चेतनास्फीतभाग्याः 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 त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वं चात्मा राम एवेत् त्वं चात्मा राम एवेत् त्वं चात्मा राम एवेत् यतुल गुणगणाधार यतुल गुणगणाधार यतुल गुणगणाधार शौरे नमस्ते शौरे नमस्ते शौरे नमस्ते त्वं चात्मा राम एवेत् यतुल गुणगणाधार शौरे नमस्ते। कारुण्यात् काममन्यं ददति खलु परे स्वात्मतस्त्वं विशेषात् ऐश्वर्यात् ईशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वं चात्मा राम एवेत् यतुल गुणगणाधार शौरे नमस्ते। ऐश्वर्यं शङ्करादीश्वर ऐश्वर्यं शङ्करादीश्वर ऐश्वर्यं शङ्करादीश्वर विनियमनं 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 विश्वतेजोहराणां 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 ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं तेजस्संहारि वीर्यं तेजस्संहारि वीर्यं विमलम् अपि यशो विमलम् अपि यशो विमलम् अपि यशो निःस्पृहैश्चोपगीतम् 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 तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गा सङ्गा सदा श्रीर् अङ्गा सङ्गा सदा श्रीर् अङ्गा सङ्गा सदा श्रीर् अखिल विदसिन अखिल विदसिन अखिल विदसिन क्वापि ते सङ्गवार्ता क्वापि ते सङ्गवार्ता क्वापि ते सङ्गवार्ता अङ्गा सङ्गा सदा श्रीर् अखिल विदसिन क्वापि ते सङ्गवार्ता तत्पादागारवासिन् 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 मुरहर भगवत्शब्दमुख्याश्रयोऽसि मुरहर भगवत्शब्दमुख्याश्रयोऽसि मुरहर भगवत्शब्दमुख्याश्रयोऽसि। तत्पादागारवासिन् मुरहर भगवच्छब्द मुख्याश्रयोऽसि। ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजः संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम्। अङ्गासङ्गा सदा श्रीर् अखिल विदसि न क्वापि ते सङ्घवार्ता तत्पादागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि। कृष्णा गुरुवायूरप्पा शरणम्। सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्द गोविन्द। श्री हरये नमः।